विश्वसंभवम् पद्मगोत्सकं प्रतीकाकं श्रियं चाप्यदोक्तम् अथो निष्ठाप्तस्यान्तेनाभ्यामुपतिष्ठति ज्वालमालाकुलं भाति स्वस्यायतनं महत् सन्ततकं शिलाभिस्त्रं भज्याकोशसन्निभं तस्यान्ते तदर्घं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महाग्निर्विश्वाच्यर्विश्वतोमुखः सोऽग्रभजन्तिष्ठन्नाहारमधुरकवि तिर्यगोत्थमदस्यायि रुक्मियन्ततः सन्तापीर्विस्वन्देहः पादतलमस्तक तस्य मध्ये वन्यसिकानिभ्योत्थापितस्थितः नीलतोयतमध्यस्थात्यन्तेव भास्वर नीवादसुगवत्वन्दी पीताभास्जनोपमा तस्याः महात्मा विवस्थितः स ब्रह्मसदिवसः हरिचन्द्रसोऽक्षरपरमस्वराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति अग्ने आयतनं वेद आयतनवान् भवति आपो वा अग्ने आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वा वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा आमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पञ्चन्यो वा अपामायतनम् आयतनवान् भवति यत्पञ्चन्यस्यायतनं वेद आयतनवान् भवति आपो वै पञ्चन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सरामं प्रतिष्ठितां वेदावृत्येवतिष्ठतिकिन्तद्विष्णोन् परमाहोकारिप्रियम्बराजनं एकोच्चार्यद्देवादिरोदीभुवे पादात् विष्णोन् परमाहो अक्षरादित्तिरुच्यते त्रिपदाद्धारयद्देवः विष्णोरेकमुत्तमम् आतनुष्यवसनुष्यवसमानमसन्तमापुरुषस्य सहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः जोलाय नमः जोललिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयितमानि मन्त्रं पवित्रम् ॐ नमो भगवते ॐ सज्जोजातं प्रपञ्चामि सज्जोजाताय वै नमो नमः भवे भवेनादि भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते स्तोत्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ राजनाय विद्महे
विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे सौवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् ॐ तत्पुरुषाय विद्महे शक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् वेदात्मनाय विद्महे यज्ञगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वज्रनखाय विद्महे दीक्षणकृष्णाय धीमहि तन्नो नारसिंहः प्रचोदयात् ॐ दासरथाय विद्महे सीतवल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे महाबलाय धीमहि तन्नो मारुतिः प्रचोदयात् ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीपुरसमस्तदेववृतां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरध्रविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सर्वजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्नामं सर्वदा प्राक्सौवातमभीतमुद्रां क्रयवन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहं जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतान् शरणागतदीनार्थपरित्राणपदायिनी सर्वस्यात्यरे देवी नारायण नमोऽस्तुते सककुङ्कुमविलेपनामलिकचुम्बिकं सूरिकां समन्दतेक्षणां सत्सचापपासाङ्कुशाम् अशेषजनमोहिनीं वर्णभूषोज्ज्वलां जपां सुमभासुरां जपविधौ स्मरेन्दम्बिकाम् ॐ जातवेदसे सुनुवां सोमवराति यतो निदहति वेदः संस्परिषति दुर्गानि विश्वानामेव सिद्धं दुर्गाच्चग्निः तावन्यवर्णां तपसां धरन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीकं शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं नारायणं व्यास्नां स्वस्य विदति दुर्गानि विश्वापश्चवत्वे बाहुलानपरिवे भवादोकाय तर्याय संज्ञा विश्वानि ना दुर्गाः जातवेदा सिद्धन्नावादित्यात्थिवर्षे अग्ने त्रिवर्मणसा गृहाणाम् अस्माकं भोज्यवेदनोनां कृतनाचितकं सह मानवग्रिमग्रिं भवेम परमहृदस्तात् सरपरिषदि दुर्गानि विश्वाक्षामदेवादिदुर्गाद्यग्निः तच्छोष्कमे ज्योतिर्वरेषु तनाच्च होतादव्यसि स्वाञ्जाग्ने तनुं प्रप्रतो यज्ञसौभागमाञ्चुष्वाघो विद्युदुष्टन्मयिजोनिषं दवेन्द्रो विष्णोरुसञ्चदेवा नागस्य पुष्पमविधं वसानो वैष्णवीं लोकैमालयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे रुद्रपत्नी च धीमहि तन्नो गौरी प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दृष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मन्त्ररूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु यन्त्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः ईशान सर्वज्ञानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मः शिवो मे अस्तु सदा शिवो श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी स्वर्णकवचालङ्कृत दुर्गाम्बिकायै नमः इति वेदोक्तसुमग्नदिव्या मन्त्रपुष्प नमस्कारान् समर्पयामि आस्ते उत्तरं देवज्यामास्ते सुदन्नेनाकृत्यामि तस्मै देवात्मतां तदग्निर्देवाः देवेभ्यो कृते श्री स्वर्णकवचालङ्कृत दुर्गाम्बिकावरदेवताभ्यो नमः छत्रमाच्छादयामि चामरं विजयामि आन्दोलिकारोहयामि गीतं श्राव्यामि वाक्यं घोषयामि वेद घोषयामि राजोपचार भक्तोपचार शब्दोपचार शास्त्रोपचार मंत्रोपचार वेदोपचार सकल समस्त उपचारः
विशेषपूजां समर्पयामि। श्रीनवरात्रोत्सवषष्ठमदिवसे स्वर्णकवचालङ्कृतदुर्गाम्बिकापरदेवतानुग्रहप्रसादसिद्ध्यर्थेन मम देशरक्षणार्थं यजमानपरिवाररक्षणार्थं यजमानबन्धुगणरक्षणार्थं समसमाजरक्षणार्थं मम प्रान्तरक्षणार्थं श्रीदेवी शरन्नवरात्रोत्सवषष्ठमदिवसे स्वर्णकवचालङ्कृत श्री दुर्गाम्बिका देवता पूजया च भगवती सर्वात्मिकाः श्री दुर्गाम्बिका परदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तो भ्रवन्तु।